भगवान केवलम सूर्य नमस्कारम सूर्यनमस्कारं करोमि तेन संपूर्ण शरीरस्य व्यायामो भवति तत्र द्वादश व्यायामः सन्ति एक ही व्यायाम में द्वादश व्यायाम भवति एक सूर्य नमस्कार में द्वादश आसन भवति प्रातः काले तत्र अमृतं मिलति प्रातः काले वर्षति न अहम सर्वदा असत्यं वदामि यदा अन्यः असत्यं वदति तदा अहम् अपि असत्यं वदामि भगवान् किमर्थं पता जानति हि कथं जानति कि सः असत्यं वदति अत्र शिबिरं दश दिनात्मकं भविष्यति यदि तस्य अस्माकं पार्श्वे रेकार्डिङ्ग् भविष्यति तु वयं वारं वारं तद् दृष्ट्वा स्मरणं कर्तुं शक्नुमः धन्यवादः इदानीं संख्यां वदामि किञ्चित् एकं द्वे त्रीणि त्रीणि चत्वारि चत्वारि पञ्च पञ्च षट् षट् सप्त सप्त अष्ट अष्ट नव नव दश दश एकम एकम द्वे द्वे त्रीणि त्रीणि चत्वारि चत्वारि पञ्च पञ्च षट् षट् सप्त सप्त अष्ट अष्ट नव नव दश दश एकम एकम द्वे द्वे त्रीणि त्रीणि चत्वारि चत्वारि पञ्च पञ्च षट् षट् सप्त सप्त अष्ट अष्ट नव नव दश दश एकादश एकादश द्वादश द्वादश त्रयोदश त्रयोदश चतुर्दश चतुर्दश पञ्चदश पञ्चदश षोडश षोडश सप्तदश सप्तदश अष्टादश अष्टादश नवदश नवदश विंशतिः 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 एकादशः एकादशः द्वादशः द्वादशः त्रयोदशः त्रयोदशः चतुर्दशः चतुर्दशः पञ्चदशः पञ्चदशः षोडशः षोडशः सप्तदशः सप्तदशः अष्टादशः अष्टादशः नवदशः नवदशः विंशतिः विंशतिः इदानीं वयं समयं न पठितवन्तः अतः सर्वप्रथमं समयं पठामः यथा अत्र एषा होरा सूची अस्ति एषा निमेष सूची होरा दर्शयति घंटा एषा मिनट दर्शयति समीचीनम् अत्र पञ्च वादनम् इदानीं कः समयः पञ्च वादनम् कः समयः पञ्च वादनम् कः समयः पञ्च वादनम् पञ्च वादनम् यदि एषा सूची अत्र भविष्यति तर्हि षट्वादनम् अत्र नववादनम् इदानीं वदन्ति अष्टवादनम् इदानीं द्वे या भवन्तः पञ्चवादनम्
अहम् रात्रिकाले एकादशवादने शयनार्थं गच्छामि।
महोदय इति वाक्यम अहम् दशवाजने वदम शयनम करोमि उचितम वा अहम् दशवाजने वदम शयनम करोमि वदम इति बात दस बजे तक दस हाँ दस वादनम यावत अथवा दस वादन पर्यंतम अहम् सायंकाले षट् वादने अत्र संस्कृतस्य ज्ञानं प्राप्तम् आगच्छामि प्राप्तं कर्तुं ये प्राप्तुं आगच्छामि प्राप्त करने के लिए प्राप्तुं ये इच्छन्ति ते कुर्वन्तु तो पंक्ति चतुष्टयं भवान् करोतु पंक्ति चतुष्टयं भवान् पंक्ति चतुष्टयं भवति मिलिता मिलित्वा न कर्तुं शक्यते मनसा सततं स्मरणीयम् मनसा सततं स्मरणीयम् वचसा सततं वदनीयम् वचसा सततं वदनीयम् लोकहितं मम करणीयम् लोकहितं मम करणीयम् लोकहितं मम करणीयम् लोकहितं मम करणीयम् भवने रमणीयम् न भोगभवने रमणीयम् न च सुखशयने शयनीयम् न च सुखशयने शयनीयम् अहर्निशं जागरणीयम् अहर्निशं जागरणीयम् लोकहितं मम करणीयम् लोकहितं मम करणीयम् मम करणीयम् लोकहितं मम करणीयम् मनसा सततं स्मरणीयम् वचसा सततं वदनीयम् लोकहितं मम करणीयम् लोकहितं मम करणीयम् न जातु दुःखं गणनीयम् न जातु दुःखं गणनीयम् निज सौख्यं मननीयम् न च निज सौख्यं मननीयम् कार्यक्षेत्रे त्वरणीयम् कार्यक्षेत्रे त्वरणीयम् लोकहितं मम करणीयम् लोकहितं मम करणीयम् लोकहितं मम करणीयम् लोकहितं मम करणीयम् मनसा सततं स्मरणीयम् वचसा सततं वदनीयम् लोकहितं मम करणीयम् लोकहितं मम करणीयम् मनसा सततं दुःखसागरे त्वरणीयम् दुःखसागरे त्वरणीयम् कष्टपर्वते चरणीयम् कष्टपर्वते चरणीयम् विपत्तिविपने भ्रमणीयम् विपत्तिविपने भ्रमणीयम् लोकहितं मम करणीयम् लोकहितं मम करणीयम् मनसा सततं स्मरणीयम् वचसा सततं वदनीयम् लोकहितं मम करणीयम् लोकहितं मम करणीयम् गहनारण्ये घनान्धकारे गहनारण्ये
सा सततं स्मरणीयम् वचसा सततं वदनीयम् लोकहितं मम करणीयम् लोकहितं मम करणीयम् न भोग भवने रमणीयम् न च सुख शयने शयनीयम् समय।
कः समयः कः समयः सार्ध षड् षड्वादनम् बहु सुमन् इदानीं यथा अत्र भवति पादोन पञ्चवादनम् ओने इति वदन्ति न पादोन पञ्चवादनम् समीचीनं पादोन इत्युक्ते यथा पादोन समीचीनं यथा एक पादः पुनः द्वितीयः तृतीयः चतुर्थ चार पहले दिए तो पादोन पञ्चवादनम् इत्युक्ते पञ्च निमेष पञ्चदश निमेष काम संधि अतः पादोन पञ्चवादनम् कः समयः पादोन पञ्चवादनम् कः समयः पादोन पञ्चवादनम् कः समयः पादोन Yeah.
चलति चलति शनै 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 मन्दं मन्दं है पुनः यहा महोदयः मन्दं मन्दं वदति एषः महोदयः शीघ्रं शीघ्रं वदति इदानीं भवन्तः वदन्तु कः कः शीघ्रं शीघ्रं खादति कः मन्दं मन्दं खादति वाक्यानि वदन्तु अहं मन्दं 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 खादामि अस्तु बहुसम्यक् अहं चायं अहं चायं मन्दं मन्दं पिबामि भवता किमर्थं पुनर्वृत्ति आसीत् अस्ति शीघ्रं शीघ्रं किमर्थं भवति शीघ्रं किमर्थं न भवति शीघ्रं गच्छति शीघ्रं शीघ्रं जल्दी जल्दी बहुत जल्दी जल्दी जाता है बहुत जल्दी जाता है यदि एक बार तो शीघ्रं यदि जल्दी जल्दी तो द्विवारं शीघ्रं शीघ्रं केजरीवाल
अत्र अस्मि सुनील महोदय अपि अत्र अस्ति
डॉक्टर अनिल महोदय अपि अत्र अस्ति महोदय अपि अत्र अस्ति अहं शयनं करोमि स्वप्नम् अपि पश्यामि बहु सुन्दरं हा उत्तमं वाक्यं इतोपि अहं मध्याह्नकाले कक्षे शयनं करोमि मम सखा अपि शयनं करोति बहु सुन्दरं एतत् मम प्रथमदिनं वर्तते अस्तु ओ बहु सुन्दरं तर्हि वक्तुं शक्नोति यथा एतत् मम प्रथमं दिनम् अस्ति परञ्च अन्तिमं दिनं न भविष्यति बहु सुन्दरं अहं वाक्यं वदामि चिन्तनम् अपि करोमि एकं वाक्यं वदन्ति अहम् अत्र तिष्ठामि अध्ययनम् अपि करोमि महोदय भवान् वदति वा अध्यापकः अस्ति अभिषेकः अपि अस्ति च इत्यस्य आवश्यकता नास्ति प्रत्येकमानवे सत्त्वगुणम् अस्ति रजोगुणम् अपि अस्ति तामसगुणम् अपि अस्ति प्रत्येकस्मिन् मानवे सत्त्वगुणम् अस्ति रजोगुणम् अपि अस्ति तामसगुणम् अपि अस्ति सन्दर्भानुसारे इतोपि वदतु अन्ये पृष्ठे अहं सन्ध्याकाले ध्यानं करोमि अपि अध्ययनम् अपि अध्ययनं प्रातःकाले अपि अपि प्रातःकाले अध्ययनम् अपि शब्द का जो प्रयोग है वो दूसरी यथा अहं जलं पिबामि दुग्धम् अपि पिबामि दूसरी चीज को बोल के तब अपि प्रयोग करना है ठीक है तथा अहम पुस्तकम पठामि वाक्यम अपि लिखामि अहम यथा रामायणं पठामि महाभारतम अपि पठामि अहम गीतं शृणोमि नृत्यम अपि करोमि अहं संस्कृतं शृणोमि अहं संस्कृतम् अपि वदामि संस्कृतम् अपि वदामि अहम् अभियान्त्रिकी पठामि सङ्गीतम् अपि पठामि बहु सम्यक् सङ्गीतम् अपि पठामि भवान् सङ्गीतं न वदति गीतं न गायति वाद्यं न वादयति परञ्च सङ्गीतं गायति गीतं गायति अस्तु स्पष्टम् इदानीं यथा महोदयस्य गृहं कुत्र अस्ति अहं न जानामि महोदयस्य निवासस्थानं कुत्र अस्ति अहं न जानामि जानीमः वयमपि न जानीमः इदानीं वदतु अहं न जानामि यथा रामचरितमानसं कः लिखितवान् अहं न जानामि सखी कुत्र अस्ति सः न जानाति अहं न जानामि
चीन चीन देशे किम भवति अहम न जानामि। हां चीन देशे किम भवति अहम न जानामि। रुड़की आईआईटी मध्ये कः कार्यक्रमः चलति अहम न जानामि। हां इतोपि किं भवति अहम न जानामि। हां बहु सम्यक्। स्व किं भविष्यति अहम न जानामि। बहु सम्यक्। भवतः जन्मदिनं किम् अस्ति अहं न जानामि। भवतः ग्रामः अथवा नगरं कस्मिन् जनपदे अस्ति अहं न जानामि। विन्नर विन्नर किम् अस्ति संस्कृतेन? विन्नर जो जीतता है, विजेता। हाँ क्रिकेट वर्ल्ड कप विजेता कहा भविष्यति अहम न जाने। वयम अपि न जाने। भवता किम चिन्तयति अहम न जानामि। हां भवान किम चिन्तयति अहम न जानामि। हां इदानीं सुनील महोदयः गच्छति। कः गच्छति? अहम गच्छति। कः गच्छति? सुनील महोदयः गतवान्। सुनील महोदयः गतवान्। सुनील महोदयः गच्छति। सुनील महोदयः गतवान्। सुनील महोदयः आगच्छति। कः आगच्छति? सुनील महोदयः आगच्छति। कः आगच्छति? सुनील महोदयः आगच्छति। सुनील महोदयः अत्र आगच्छति। सुनील महोदयः आगतवान्। कः आगतवान्? सुनील महोदयः आगतवान्। सुनील महोदयः अत्र आगतवान्। सुनील महोदयः पठति। कः पठति? सुनील महोदयः पठति। सुनील महोदयः पठितवान्। कः पठितवान्? सुनील महोदयः पठितवान्। सुनील महोदयः पठितवान्। सुनील महोदयः लिखति। कः लिखति? सुनील महोदयः लिखति। सुनील महोदयः लिखितवान्। कः लिखितवान्? सुनील महोदयः लिखितवान्। सुनील महोदयः उपविशति। कः उपविशति? सुनील महोदयः उपविशति। सुनील महोदयः उपविष्टवान्। कः उपविष्टवान्? सुनील महोदयः उपविष्टवान्। उपविष्टवान् उपविशति। सुनील महोदयः आसन्दे उपविष्टवान्। समीचीनम्। सुनील महोदयः मध्याह्नकाले भोजनं कृतवान्। सुनील महोदयः सायंकाले पञ्चवादने चायं पीतवान्। समीचीनम्। सुनील महोदयः सार्ध पञ्चवादने अत्र आगतवान्। सुनील महोदय कदा अत्र आगतवान्? भवान् कदा अत्र आगतवान्? अत्र आगतवान् अहं पञ्चवादने अत्र आगतवान्। आगच्छामि आगतवान्। एतत् पत्रकम् अस्ति, पत्रकं पश्यन्तु एकवारम्। अत्र अस्ति चतुर्थ एका एकं द्वे त्रीणि चत्वारि चतुर्थपङ्क्तौ यथा गच्छति गतवान्। बालकः गच्छति बालकः गतवान्। स्पष्टम्? अहं वर्तमानकाले वदामि बालकः गच्छति। भवन्तः वदिष्यन्ति बालकः गतवान्। समीचीनम्। बालकः पठति। एकवारं केवलं शब्दाभ्यासमेव कुर्मः। गच्छति गतवान्। उच्चस्वरे पठति पठितवान्। पठति पठितवान्। क्रीडति क्रीडितवान्। वदति उक्तवान् उक्तवान्। पिबति पीतवान्। लिखति लिखितवान्। नयति नीतवान् नीतवान्। पश्यति दृष्टवान्। भवति अभवत् अभवत्। अत्र
अपवाद भविष्य मिलति मिलितवान यजति यजतवान खादति खादितवान जानाति ज्ञातवान करोति कृतवान शृणोति श्रुतवान ददाति दत्तवान प्रेषयति प्रेषितवान प्रक्षालयति प्रक्षालितवान स्थापयति स्थापितवान उत्तिष्ठति उत्तिष्ठवान उत्थितवान उत्तिष्ठति उत्तिष्ठवान उपविशति उपविष्टवान उपविष्टवान स्मरति स्मृतवान आगच्छति आगतवान आगच्छति आगतवान स्वीकरोति स्वीकृतवान स्वीकृतवान आनयति आनीतवान समीचीनम् एतावदेव पर्याप्तम् अस्ति इदानीं वाक्यनिर्माणं कुर्मः यथा गतवान् बालकः प्रातः काले विद्यालयं गतवान् बालकः प्रातः काले कुत्र गतवान् छात्रः दशवादने पुस्तकं पठितवान् छात्रः कति वादने पुस्तकं पठितवान् अंतः बहि सुनील महोदय बहि गतवान् पुनः अंतः आगतवान् पुनः आसन्दे उपविष्टवान् पुस्तकं पठितवान् लेखं लिखितवान् गीतं गीतवान् फलं खादितवान् चायं पीतवान् नृत्यं नृत्तवान् मनमोहन सिंह महोदय दश वर्षाणि भारत देशं परिपालनं कृतवान् सम्यक् वाक्यं किं दश वर्षाणि वर्षाणि परिपालनं कृतवान् प्रधानमन्त्रीरूपे रूपेण दश वर्षाणि परिपालनं कृतवान् अथवा राज्यं कृतवान् अथवा प्रधानमन्त्री दायित्वं निर्वहणं कृतवान् प्रातःकाले किं खादितवान् न जानामि मध्याह्नकाले किं खादितवान् अहमपि न जानामि अवगतवान् अहम् अवगतवान् भवान् किं प्रष्टुम् इच्छति अहम् अवगतवान् पूर्वसप्ताहे भवान् कति दिनानि स्नानं कृतवान् अहं न जानामि अद्य सर्वे छात्राः शिक्षकाः इदानीं यथा किमस्ति सुनील महोदयः गच्छति कः गच्छति सुनील महोदयः सुनील महोदयः
अन्तः आगतवान्। श्री महोदय बालकाः आगच्छन्ति। के आगच्छन्ति? Gracias.
मित्र अहम यहाँ प्रत्येषा कृते प्रयोग सह कृतवान् बालकः कृतवान् अहम् कृतवान् भवान् कृतवान् पुल्लिंगे सर्वेषां कृते समीचीनम् स्त्रीलिंगे भिन्नं भविष्यति स्व चर्चां कुर्मः तस्य समीचीनम् पुल्लिंगे गतवान् स्त्रीलिंगे गतवती स्पष्टम् बालकः गतवान् बालिका गतवती क्रीडितवान् उक्तवान् पीतवान् लिखितवान् नीतवान् दृष्टवान् अभवत् अग्रे मिलितवान् त्यक्तवान् खादितवान् ज्ञातवान् कृतवान् श्रुतवान् दत्तवान् प्रेषितवान् प्रक्षालितवान् स्थापितवान् उत्थितवान् उपविष्टवान् स्मृतवान् आगतवान् आगतवती स्वीकृतवान् स्वीकृतवती आनीतवान् आनीतवती गृहीतवान् गृहीतवती क्रीतवान् क्रीतवती सूचितवान् सूचितवती सूचितवती रुदितवान् रुदितवती रुदितवती निंदितवान् निंदितवती इष्टवान् इष्टवती इष्टवती सक्तवान् सक्तवती आहूतवान् आहूतवती आहूतवती समीचीनम् तो एक बार गतवान् गतवती गतवान् इत्यस्य बहुवचने शीघ्रं शीघ्रं वदामः गतवान् पठितवान् लिखितवान् उक्तवान् स्मृतवान् उपविष्टवान् उत्थितवान् पठितवान् लिखितवान् गीतवान् गतवान् उक्तवान् हसितवान् लिखितवान् उदितवान् प्रेषितवान् प्रक्षालितवान् दत्तवान् स्थापितवान् स्पष्टम् स्त्रीलिङ्गे गतवती गतवत्यः गतवती गतवत्यः पठितवती पठितवत्यः लिखितवती लिखितवत्यः उक्तवती हसितवती हसितवत्यः नृतवती उक्तवती पठितवती रुदितवती लिखितवती हसितवती उपविष्टवती स्पष्टम् वाक्यानि वक्तुं शक्नोति यथा बालिका पुस्तकं पठितवती बालिकाः पुस्तकं पठितवत्या बालिका गीतं गीतवती बालिकाः गीतं गीतवत्या महिला वस्त्रं प्रक्षालितवती प्रक्षालनं करोति प्रक्षालितवती महिलाः वस्त्रं प्रक्षालितवत्या समीचीनम् लघु बाला भवति बाला रुदितवती बालाः रुदितवत्या स्पष्टम्
तर्हि वाक्यानि वक्तुं शक्नुवन्ति मम मित्राणि होलीदिवसे वर्णं क्रीडितवन्तः मम सखी अपि क्रीडितवती गृहे न गत्वा अथवा गृहं न गत्वा बहु उत्तमं वाक्यम् इतोपि अन्ये मूलस्थान दृश्यते कौन से भवन में रहते हैं ये चार बार भी संस्कृत में बोल सकते हैं प्रयत्न करो मूलस्थान कथम कदा कुत्र अस्ति मूलस्थान होम टाउन प्रयत्न करो मम नाम विंध्यवासिनी प्रसाद मम मम विभाग जनपद अभियांत्रिकी अस्ति मम भवन राधाकृष्णन भवन अस्ति मम गृह नगर अयोस्थ मम नाम प्रीति अस्ति मम विभागं गणित शास्त्रे अस्ति मम भवनं नाम कस्तूरबा भवन अस्ति मम नगरं नाम जयपुर नगरम् अस्ति यदि सम्यक् नास्ति महोदय विष्णु महोदय सम्यक् उत्तमं अग्रे मम नाम ऋषि अस्ति अहम स्थापत्य कला अभियांत्रिकी विभागे पठामि मम गृह अहम छिंदवाड़ा नगरे निवसामि निवसामि सत्यम हाँ सम्यक् अहम कोटले भवनम निवसामि हाँ कोटले भवने निवसामि उत्तमम् मम नाम पल्लव अस्ति अहम जनपद अभियांत्रिकी विभागे चतुर्वर्ष अंतिम सत्र छात्र अस्ति अहम रविंद्र भवन मध्ये वसति वसामि महोदय भवन मध्ये नास्ति भवने अहं बिहार राज्ये वास करोमि वासं करोमि मम नाम दिगन्तः अस्ति अहं धातुकर्म एवं पदार्थ अभियांत्रिकी विभागे छात्रम् अस्मि अस्ति मम अहं गोविंद भवने तिष्ठामि मम निवासः विशाखापट्टनम नगरे अस्ति भवतः जीवनस्य लक्ष्यं किम् अस्ति मम जीवनस्य लक्षणं मम नाम दिवाकरः अस्ति अहं धातुकर्म एवं पदार्थ अभियांत्रिकी विभागे पठामि अहं गोविन्दभवने तिष्ठामि मम मूलस्थानं गोवाराज्ये आदगाव ग्राम नामक लघुग्रामम् अस्ति भवनम्
सुनील महोदय एकं कथा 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 संख्यां आदो संख्या संख्या पढ़ा दो किंचित है ना संख्या स्मरणम अस्ति संख्या किसको किसको याद अस्ति संख्या कितना याद अस्ति सर्वे सर्वे स्मरणम करने वस्ति सर्वे वदाम एकम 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 द्वे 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 त्रीणि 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 चत्वारि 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 पञ्च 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 षट् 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 सप्त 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 अष्ट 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 नव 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 दश दश एकम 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 द्वे द्वे त्रीणि त्रीणि चत्वारि चत्वारि एकम एकम द्वे द्वे त्रीणि त्रीणि चत्वारि चत्वारि एकम द्वे एकम द्वे दर्शयामि भवन्तः वदन्तु सम्यक् एकं द्वे त्रीणि चत्वारि पञ्च षट् सप्त अष्ट नव दश सप्त सप्त षट् त्रीणि द्वे चत्वारि पञ्च नव दश चत्वारि द्वे पञ्च षट् कराभ्यां फट् कराभ्यां फट् पञ्च षट्
तत्र श ज्येष्ठा सन्ति तो तैः एषा प्रदर्शनी निर्मिता अस्ति
इत्युक्ते अत्र विज्ञानविषयमस्ति, रसायनशास्त्रमस्ति, गणितमस्ति, यत्किमपि अस्माकं संस्कृते नीतमस्ति तत् तस्य विषये बहिः तत्र प्रदर्शनी अस्ति, विज्ञानप्रदर्शनी, तद् वयम् एकवारम् अवश्यमेव द्रष्टुं शक्नुमः, दृष्ट्वा गच्छामः। महोदय स्वप्रसदकक्षा नास्ति सर, बताइए। अस्तु, एकता मंत्र मैडम, एकता मंत्र मम नाम हेमन्तः, अहं जनपद अभियान्त्रिकी विभागे छात्रः अस्मि। इदानीं किं भवति, अत्र वयं पठामः वदामः, किन्तु गृहे गत्वा यदा वयं वाक्यनिर्माणं कर्तुम् इच्छामः तदा एतत् किम् अस्ति वयं जानीमः हिंदी मध्ये किमस्ति, आङ्ग्ल मध्ये किमस्ति, किन्तु संस्कृत मध्ये किमस्ति एतत् वयं न जानीमः। तर्हि तस्य कृते एकम् उपायमस्ति, तत्र भवान् गच्छतु, तत्र आङ्ग्ल मध्ये अथवा हिन्दी मध्ये लिखतु, तत्पश्चात् संस्कृते किं भविष्यति भवान् अन्यापि किमस्ति, वयं प्रतिदिनं समाचारपत्रं पठामः, AIR न्यूस् अस्ति भारत मध्ये, तत् सा प्रतिदिनं संस्कृते प्रातःकाले संध्याकाले बुलेटिनं प्रसारयति, एवं ते ता किं करोति, SMS अस्ति, भवान् तत्र गच्छतु, एतत् लिंक मध्ये गच्छतु, तत्र एक फॉर्म महोदय किम् अस्ति, आवेदनपत्रम् अस्ति, तत्र तत् पूर्णं करोतु, तत्पश्चात् भवतः पार्श्वे प्रतिदिनस्य समाचाराः किं सन्ति तत् ते आगच्छन्ति, तानि आगच्छन्ति लोकसभायां सम्यक् अव्यय शब्द अस्ति, तस्य लिङ्ग् वचन न भविष्यति, यत्र अपि प्रयोगं भविष्यति तत्र सम्यक् एव भविष्यति, सा सम्यक् रूपेण करोति, सः अपि सम्यक् रूपेण करोति, कक्षा नास्ति, परश्वः किम् अस्ति, परश्वः अपि कक्षा नास्ति, कः आगमिष्यति, भारतीयप्रौद्योगिकसंस्थानं मुम्बैतः महोदयः आगमिष्यति श्वः सन्ध्यासमये पञ्चवादनसमये आचर्यते, रात्रिसमये यदि भवान् इच्छति निसन्दिग्धं गेस्ट् हौस् अस्ति, अतिथिगृहम् अस्ति, इसको इंटरेस्ट हो आके पर्सनली इंटरेक्ट कर सकते हैं, आपको जो भी मन में है प्रतिवाद में बाबा बोलो रात्रि भोजन का समय 9 बजे शोहर शोहर रात्रि समय यदि भाव नहीं चले इज अप टू यू।
अगर बात करना चाहते हैं उनसे पर्सनल उनसे कर सकते हैं सह किन कारण संस्कृत रिसर्च कृतवान सह जीवन लक्ष्य की हम लोग टेक्निकल इंस्टीट्यूट में आज के जमाने में क्या काम कर सकते हैं यूटिलिटी से मतलब तो परश्व सर्वेभ्य कृपया पंचवादने आगमिष्यति आगच्छतु आगच्छतु बहु सभागर स्नैक्स अपि अस्ति सार्ध पंचवादने भाषणम् अस्ति कृपया इंटरेस्टिंग सवाल प्रश्न पृच्छतु बहु सभा सभागर मध्ये जनरल ऑडियंस आएंगे तो केवल सुनने के लिए आएंगे बट मीनिंगफुल क्वेश्चन Why Sanskrit is relevant in technical institutions? सब क्या करते हैं? जो meaningful है, बहुत लोग मन में रहता है, बट पूछेंगे नहीं। आप ये सोच के वो बहुत सभागर में लेक्चर के बाद जो सेशन होगा क्वेश्चन आंसर्स की, उसमें कुछ सवाल पूछ सकते हैं ताकि बाकी लोग भी उनसे बेनिफिट लें। एक समाचार है और मंगलवार सप्ताह ये कर सकते हैं कि दो तीन मिनट कोई एक आके न्यूज बोलेंगे ऐसे जैसा अभी तीन वाक्य है ना हर रोज कोई आके न्यूज बोल सकते हैं दूरवाणी मध्ये कोऽपि प्रयत्नम् आरम्भम् अभवत् किम् आरम्भ शुरू कर दिया क्या फोन में जब आता है आपके भवन में दिवाकर महोदय कृतवान संस्कृत है ना संस्कृत में ना वदतु भवन मध्ये स्कूल मध्ये बहिः क्लास मध्ये संस्कृत वातावरणं निर्माणं कर्तुं भवन्तः सर्वे प्रयत्नं करोतु केवलं कक्षा मध्ये नास्ति एतत् कक्षा कुत्र अस्ति कौन से विभाग में है कौन सा भवन भवन का अध्ययन विभाग तो सब भवनों का संस्कृत में भी आप देख लीजिए और एक बार ऐसे कर सकते हैं कोई उम्र चुन लीजिए 16 आईआईटीज का कैप्शन है जैसे आईआईटी टीचर है कमम बिना रखने का 16 आईआईटीज से क्या है भाई हम सबे राजा कोई एक मौका चले जाए खुद इनिशिएट ले लीजिए एक बार हम अत्र प्रेजेंट करो आईआईटी खड़गपुर योग का कर्मसु कौशल ऐसे इसका मीनिंग भी हिंदी में बदल दीजिए भगवत गीता में आता है योग का कर्मसु कौशल 16 आईआईटीज का संस्कृत वाक्य ने कौन बोलेंगे हस्तम उत्तर बहुत है नाम पहले सतेंद्र मम नाम सतेंद्र सतेंद्र कब करेंगे कदा मंगलवार से बुधवार से मंगलवार से ये तो बहुत तो मंगलवार से संजीत सतेंद्र सतेंद्र महोदय 16 16 का भारतीय प्रौद्योगिकी संस्थान ने संस्कृत वाक्य ने उत्तम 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 और वाहन जो है सिलेक्टेड पोस्टर प्रदर्शन के लिए है साइंटिफिक नॉलेज इन संस्कृत लिटरेचर तो हम फर्स्ट लेक्चर भी रखेंगे आप कृपया पश्यतु एंड हॉनेस्ट फीडबैक ददतु ईमेल मध्ये एकादुक मंत्र मिलित्वा दयाम अहम वदामि एकम द्वे मिलित्वा आरभ शुभ रात्रि।